योगिन्यै नमः सौः क्लीं ऐं श्रीं ह्रीं ऐं द्वितीयावरणे पूजयामि द्वितीयावरणे पूजयामि ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः हरं ह्रीं ह्रूं ह्रैं ह्रौं हः आं ह्रीं ह्रूं सर्वसंक्षोभणचित्राधिष्ठितकृत्तयोगिन्यै नमः सौः क्लीं ऐं श्रीं ह्रीं ऐं तृतीयावरणे पूजयामि तृतीयावरणे पूजयामि ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः श्रां श्रीं श्रूं श्रैं श्रौं शः आं ह्रीं क्रों सर्वसौभाग्यदायकचक्राधिष्ठितसम्प्रदाययोगिन्यै नमः सौः क्लीं ऐं श्रीं ह्रीं